श्रीनृसिंहकवचम्। नारद उवाच इन्द्रादिदेववृन्देश ईड्येश्वर जगत्पते महाविष्णोर्नृसिंहस्य कवचम् ब्रूहि मे प्रभो यस्य प्रपठनाद्विद्वान् त्रैलोक्यविजयी भवेत्। ब्रह्मोवाच शृणु नारद वक्ष्यामि पुत्रश्रेष्ठतपोधन कवचम् नरसिंहस्य त्रैलोक्यविजयी भवेत्। स्रष्टाहम् जगताम् वत्स पठनाद्धारणाद्यतः लक्ष्मीर्जगत्त्रयम् पाति संहर्ता च महेश्वरः। पठनाद्धारणाद्देवाः बहवश्च दिगीश्वराः ब्रह्ममन्त्रमयम् वक्ष्ये भ्रान्तादिविनिवारकम् यस्य प्रसादाद्दुर्वासाः त्रैलोक्यविजयी भवेत्। पठनाद्धारणाद्योऽस्य शास्ता च क्रोधभैरवः त्रैलोक्यविजयस्यापि कवचस्य प्रजापतिः। ऋषिश्छन्दस्तु गायत्री नृसिंहो देवता विभुः क्षौम् बीजम् मे शिरः पातु चन्द्रवर्णो महामनुः। ॐ उग्रम् वीरम् महाविष्णुम् ज्वलन्तम् सर्वतोमुखम् नृसिंहम् भीषणम् भद्रम् मृत्युम् नमाम्यहम्। 32 मन्त्रो मन्त्रराजः सुरद्रुमः कण्ठम् पातु ध्रुवम् क्षौम् हृद्भगवते चक्षुषी मम। नरसिंहाय च ज्वालामालिने पातु कर्णकम् दीप्तदंष्ट्राय च तथा अग्निनेत्राय नासिकाम् सर्वरक्षोघ्नाय च तथा सर्वभूतहिताय च सर्वज्वरविनाशाय दह दह पदद्वयम् रक्ष रक्ष वर्म मन्त्रः स्वाहा पातु मुखम् मम। तारादिरामचन्द्राय नमः पातु हृदम् मम। क्लीम् पायात् पार्श्वयुग्मम् च तारो नमः पदम् ततः। नारायणाय नाभिम् च आम् ह्रीम् क्रौम् क्षौम् च हुम् फट् षडक्षरः कटिम् पातु ॐ नमो भगवते पदम्। वासुदेवाय च पृष्ठम् क्लीम् कृष्णाय क्लीम् ऊरुद्वयम् क्लीम् कृष्णाय सदा पातु चानुनी च मनूत्तमः। क्लीम् ग्लौम् क्लीम् श्यामलाङ्गाय नमः पायात्पदद्वयम् क्षौम् नृसिंहाय क्षौम् च सर्वाङ्गम् मे सदावतु इति ते कथितम् वत्स सर्वमन्त्रौघविग्रहम्। तव स्नेहान्मयाख्यातम् गृह्णीयात् कवचम् ततः गुरुपूजाम् विधायाथ गृह्णीयात् कवचम् ततः सर्वपुण्ययुतो भूत्वा सर्वसिद्धियुतो भवेत्। 108 चास्य पुरश्चर्या विधिस्मृतः हवनादीन् 10 कृत्वा तत्साधकोत्तमः। ततस्तु सिद्धकवचो रूपेण मदनोपमः स्पर्धामुद्धूय भवने लक्ष्मीर्वाणी वसेत्मुखे पुष्पाञ्जल्यष्टकम् दत्त्वा मूलेनैव पठेत् सकृत् अपि वर्षसहस्राणाम् पूजानाम् फलमाप्नुयात्। भूर्जे विलिख्य गुटिकाम् स्वर्णस्याम् धारयेद्यदि कण्ठे वा दक्षिणे बाहौ नरसिंहो भवेत् स्वयम् योषित्वामभुजे चैव पुरुषो दक्षिणे करे बिभ्रयात् कवचम् पुण्यम् सर्वसिद्धियुतो भवेत्।
काकवन्ध्या च या नारी मृतवत्सा च या भवेत् जन्मवन्ध्या नष्टपुत्रा बहुपुत्रवती भवेत् कवचस्य प्रसादेन जीवन्मुक्तो भवेन्नरः त्रैलोक्यम् क्षोभयत्येवम् त्रैलोक्यविजयी भवेत् भूतप्रेतपिशाचाश्च राक्षसा दानवाश्च ये तम् दृष्ट्वा प्रपलायन्ते देशाद्देशान्तरम् ध्रुवम् यस्मिन् गृहे च कवचम् ग्रामे वा यदि तिष्ठति तद्देशम् तु परित्यज्य प्रयान्ति ह्यति दूरतः।